ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अष्टाशीतितमं दशकं श्रीसन्तानगोपालोपाख्यानम्। प्रागेवाचार्यपुत्रा हृदि निशमनया स्वीय षट्सूनुवीक्षां काङ्क्षन्त्या मातुरुक्त्या सुतलभुवि बलिं प्राप्यतेनार्चितस्त्वं दातुशापाधिरण्यान् पितकशिपु भवान् शौरिजा कंसभग्नान् आनीयैनान् प्रदर्श्य स्वपदमनयथाः पूर्वपुत्रान् मरीचेः। श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलाश्वन् नृपतिं च भक्तिपूर्णं युगपत्वमनुगृहीतु कामः मिथिलां प्रापिततापसैः समेतः। गच्छन् विमूर्तिरुभयोर्युगपन्निकेतम् एकेन भूरि विभवैर्विहितोपचारः अन्येन तद्दिनबुधैश्च फलौदनाद्यैः तुल्यं प्रसेधितददाथ च मुक्तिमाभ्यां भूयोऽथ द्वारवत्यां द्विजतनयमृतिं तत्प्रलापानपि त्वं को वा दैवं निरुन्द्यादिति किल कथयन् विश्वोडाप्यसोढाः जिष्णोर्गर्वं विनेतुं त्वयि मनुजधिया कुण्ठितां चास्य बुद्धिं तत्त्वारूढां विधातुं परमतमपदप्रेक्षणेनेति मन्ये। नष्टाष्टास्य पुत्राः पुनरपि तव तूपेक्षया कष्टवादः स्पष्टो जातो जनानामथ तदवसरे द्वारकामापपार्थः मैत्र्या तद्रोषितोऽसौ नवमसुतमृतौ विप्रवर्यप्ररोदम् श्रुत्वा चक्रे प्रतिज्ञामनुपहृतसुतः सन्निवेक्ष्ये कृशानुम् मानीस त्वामपृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः उन्दानसूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे यां यामैन्द्रीं ततान्यासुरवरनगरीर्विद्यया असाध्यसद्यः मोघोद्योगपतिष्यन् हुतभुजि भवता सस्मितं वारितोऽभूत् साधन्तेन प्रतीचिं दिशमतिजविनास्यन्दनेनाभियातः लोकालोकं व्यतीतस्तिमिरभरमथो चक्रधाम्ना निरुन्धन् चक्रां शुक्लिष्टदृष्टिं स्थितमत विजयं पश्य पश्येति वारां पारे त्वं प्राददर्श किमपि हि तमसां दूरदूरं पदन्ते तत्रासीनं भुजङ्गाधिपशयनतले दिव्यभूषायुधाध्यैः आवीतं पीतचेलं प्रतिनवजलदश्यामलं श्रीमदङ्गं मूर्तीनामीशितरां परमिह तिसृणाम् एकमर्थं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसखसहितो नेमिथ क्षेमरूपम्
युवा मामेव द्वावधिकवृतान्तर्हिततया विभिन्नौ सन्द्रष्टुं स्वयमहमहार्षं द्विजसुदान् नयेन्द्रन्द्रागेतानिति खलु वितीर्णान् पुनरमून् द्विजायादायादाः प्रणुतमहिमा पाण्डुजनुषा एवन्नानाविहारैर्जगतभिरमयन् वृष्णिवंशं प्रपुष्णन् नीजानो यज्ञभेदैरतुलविहृतिभिः प्रीणयन्नेन नेत्राः ऊभारक्षेपदम्भात्पदकमलजुषां मोक्षणायावतीर्णः पूर्णं ब्रह्मैव साक्षाद्यदुषु मनुजतारूषितस्त्वव्यलासीः प्रायेण द्वारवत्यामवृतदयितदा नारदस्त्वद्रसार्द्रस्तस्माल्लेभे कदाचित् खलु सुकृतविधे त्वत्पिता तत्त्वबोधम् भक्तानामग्रयायी स च खलु मतिमानुद्धवस्त्वत्तएवः प्राप्तो विज्ञानसारं स किल जनहितायाधुनास्ते बदर्याम् सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्द्रभीतिस्नेह द्वेषानुरागप्रभृतिभिरतुलैरश्रमैर्योगभेदैः आर्तिन्तीत्वा समस्ताममृतपदमगुः सर्वतः सर्वलोकाः सत्वं विश्वार्तिशान्त्यै पवनपुरपते भक्तिपूर्त्यै च भूयाः इति श्रीमन्नारायणीये श्रीसन्तानगोपालोपाख्यानं नाम अष्टाशीतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।